Jai Shri Krishna. This video is for Gita Olympia 2025. I am now going to recite Bhagavad Gita Dvitiyodhyayah Sankhya Yogam. Om Shri Gurubhyo Namaha. Om Shri Paramatmane Namaha. Shrimad Bhagavad Gita Atha Dvitiyodhyayah. Sanjaya Uvacha Tam Tatha Krupayavishtamashrupornakulekshanam Vishidantamidam Vakyamuvacha Madhusudana. Shri Bhagavanuvacha Kutastvakashmalamidam Vishame Samupasthitam Anaryajushtamasvargyamakirtikaram कैब्ल्यमास्मगमः पार्थनैतत्त्वय्युपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वा तिष्ठ परन्तप. अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके. हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः. यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखे धार्तराष्ट्राः. कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः. यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्. न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम्. अवाप्य भूमा वसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम्. संजय उवाच एवमुक्त्वा हृषीकेशं गुडाकेशः